अस्य श्रीविष्णुमाया दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीनारद भगवान् ऋषिः, अनुष्टुप् छन्दः, श्रीविष्णुमाया परमात्मा देवता, ह्रां बीजं, ह्रीं शक्तिः, ह्रूं कीलकम्। श्रीविष्णुमाया प्रसादसिद्ध्यर्थे जपे विनियोगः। ह्रामित्यादिषडङ्गन्यासः, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम्। ध्यायेत् उमापतिकूलिवागा भाग्यपुत्रम् वेत्रोज्ज्वलत्करतलं नयनाभिरामम् विश्वरूपवश्यगात्रं महिषवाहनं वाञ्छितार्थफलप्रदं विष्णुमायाश्रियम्। ॐ नमो भगवते विष्णुमायाय। ॐ विष्णुं विष्णुमहारूपो शिवपुत्रो जनप्रभुः विश्वतः परमाध्यक्ष विश्वनाथ विशेषदृक् करजधारी सुराध्यक्षः सोममौलीशनन्दनः कामदः सकलः साक्षी विरूपाक्षप्रदर्दनः कामेश कोमलाङ्गश्च केशवः करुणाकरः कल्याणी वरदाङ्गः श्रीकल्याणफलदायकः सर्वशास्त्रपुराणश्च स्थाणवे भूतनायकः सुरार्चितसुराधीशो शूरशौरिर्जनेश्वरः जटाधरो विक्रमाङ्गो जनसेवनतत्परः जितामित्रो विघ्ननाशो जानकीशः कर्मभटः ब्रह्मिष्ठो कर्मनिरतो ब्रह्मानन्दनन्दनः ब्रह्मादिवेद्य ब्रह्मज्ञो ब्रह्मकृद्ब्राह्मणप्रियः जलन्धर रिपुज्येष्ठो ज्येष्ठराजाधिसेवितः जलप्रियो जन्महीनो जालन्धरपीठस्थितः पार्वतीतनयः शम्भुः पवनानलसंयुतः पद्मनयनः पावनः परमैश्वर्यदायकः वेत्रधरच्चारुकेशः सूत्रशोभितकन्धरः गोत्रदेवगुरुश्रेष्ठः गात्रभूषितसुवेशः सूर्यतैजसः शोभाङ्गो सूर्यचन्द्रवरनेत्रः आर्यवंशप्रभुप्रोक्तः कार्यकारणविशेषः नामपारायणप्रीतनन्दिकेशः सुरक्षणः कामेशमहिषीवन्द्य कान्दारकुलदेवतः कम्बुग्रीवो गणाध्यक्षो कामसञ्जीवनौषधिः कालकण्ठो कामदहनो कामारितनयो निधिः नाट्यप्रियो नाट्यरूपो नाट्यरूपावतारकः नक्षत्रो नीलचिकुरो नानावर्णनिरञ्जनः स्थूलकर्णस्थूलबाहो स्थरस्थिर्विचक्षणः स्थावराङ्गो अचलाङ्गश्च सकलतन्त्रविशेषः अग्रजो आदिशेषश्च अंशुमानभिमानकः अनिर्विण्णो अप्रमेयश्च अन्तर्यामी अनुत्तमः मूलाधाराम्बुजावासो मूलप्रकृतिरूपिणः। मूलविद्या पूर्णविद्या मूल्याधिष्ठितप्रवरः। स्वाधिष्ठानाम्बुजगतवारिवाहगुणाश्रयः। स्वस्तिकृत् स्वस्तिभुक् स्वस्ति कामी दुःस्वप्ननाशनः। मणिपूरकचक्रस्थ अचलाग्निज्वालामुखः। मणिद्वीपान्तर्गतः श्रीचक्रराजप्रजापतिः। अनाहताब्जनिलयो वायुवाहनधर्मजः। अनन्यपुण्डरीकाक्षप्राणदापन्नतारकः। विशुद्धिकमलश्रेष्ठो वाग्मी हुङ्कारनायकः। विशुक्रफलदानखो वीरशूरपराक्रमः। आज्ञापीठस्थपापारी विज्ञानफलदायकः। आञ्जनेयात्मरसज्ञो आयुर्वर्धनकारकः। सहस्राराम्बुजगतत्तप्तसोमाब्जलोचनः। सुमुखो सुपर्णो वरः सप्तस्वरेश सद्गुरु। मुमुक्षुर्मोहनिर्भिन्नो महाप्रलयसाक्षिणः। मुक्तिप्रदो मुक्तिरूपो मुक्ताभरणभूषितः। सोमनाथो लोकनाथः सामगानशुभेक्षणः। सारमती शूरसिंह विष्णुमायापरायणः। भूतावासो मधुप्रीतो वेदसंरक्षणाच्युतः। भूमिवन्द्यो भगाराध्यो कौलमार्गसुतत्परः। देवेशो दण्डनीतीशो द्रोहिनाशक अंशुमान्। देवसेनापति नेता देवस्थान भगवन्तः। भुवनेश्वरी सम्प्रीतवीतशोककलामृतः। भूतिविज्ञानकलिकः सोमरसार्घ्यतत्परः। कुन्दारण्यमहाभागः कूलिवाकाप्रियङ्करः। महाभोगसमाराध्य भगाराध्यो बृहत्तनुः। ढागीनढम्बुनाशश्च डामर्यादिविराजितः। डमरुनादसुप्रीतो सूर्यतेजः सुप्रसन्नः। देवाराध्य ऋषिश्रेष्ठ दक्षिणाम्नायमङ्गलः। देवादिदेवतनयो नारदाह्लादपिङ्गलः। पायसानप्रियार्होर्ह प्रत्येकपूजाफलद। पाशहस्तपाशनाडी पेशलो परमानन्दः। नारद प्रेम भरतो भारतखण्डताण्डवः। दामधरो दानकरो बालदामोदरः सहः। आदित्यरूपो अभेद्यश्च ग्रहगणसुमधारी। आदिशेषच्छत्रहितो आदिनारायणरूपः। शैवः शैव क्रियाकर्मः शक्तिः शाक्तेयकर्मणः। शास्तारसोदरः पुण्यः शार्ङ्गधनुरूपधरः। युवराजो युवप्रजप्रजातत्परसेवकः। योगो योगफलदो योगिवर्ययोगेश्वरः। पञ्चप्राणप्रियादर्शः पञ्चभूतसमन्वितः। पञ्चाब्दिः पञ्चाग्निश्च पञ्चाङ्गसुगुणान्वितः। पञ्चब्रह्मसमाराध्य पञ्चहस्तेन पूजितः। पञ्चबाणविरिञ्चात्म पञ्चामृतसागराशे। विश्वमूर्तिर्विश्वकीर्तिर्विश्वदर्पार्तिमोचकः। विश्वेश्वरकृपास्फूर्तिः श्रीमद्भागवतेश्वरः। निश्चयाङ्गो निश्चिताज्ञो निश्चयच्छिन्न संशयः। निशाचरपतिध्वंसनिस्त्रैगुण्यभवानलः। ह्रीङ्कारो हुङ्कारतनो ह्रीं मनाकृष्टाट्टहासः। हव्यवाहो हेमनिभो महाहैमवतीसुतः। क्रोधा क्रोधक्रोडहस्तत्तपनोडुपकुण्डलः। अक्रूरान्तर्गतः श्रीमान् अक्रमारिसुविक्रमः। अशोकशोकहरण आशीर्वादप्रदायकः। आश्रमश्रमदानश्च आश्रितः करुणाश्रयः। वेदवेदाङ्गसम्पूज्य वर्चस्वी ब्रह्मवर्चस्वी। वैद्यापूर्ववैद्यवरवेद्यो महावैद्यनाथः। भद्रमूर्तिर्भद्रकीर्ति महिषभद्रासनाशे। रुद्रप्रियरुद्रमूर्ति रौद्रभद्रकाळीप्रियः। कालिकात्मबलाध्यक्ष कालीकूली समावृतः। कूलिकुन्दारण्यराज कौलमार्गक्रियापदः। मायाभोगफलकाम वामसेव्य इभेक्षणः। मायामोहिनी वरद मृणालो मदगर्वितः। देवदेवेश निर्भिन्नो देवाङ्गो वेदवित्कविः। देवस्थानपुराणेश प्रत्यक्षवर्तिष्णो ध्रुवः। सनकादिऋषिध्येय नारदादिसुकीर्तितः। तण्डुमद्दलताळज्ञो नर्तनावतारसुरः। कुक्षिकल्पसमाधिस्थः प्रज्ञानगुणदायकः। कुण्डलिनीतल्पस्थितभवसागरतारणः। नाट्यप्रियो नाट्यतनो नानाभरणभूषितः। नर्तनावतारस्वामिन्नारायणपदार्चितः। सामभेददण्डप्रदो सामरस्य परायणः। सदा सुमुखो हंसाङ्गो हंसयोगप्रचारकः। कर्मा कर्मनियुक्ताङ्गो कृशकाश्यपपूजितः। कर्पूरतिलकाञ्जितच्चाम्बेयकुसुमप्रियः। अश्विनीक्षेत्रनिर्मग्न अश्वारूढपुरातनः। ससुरासुररक्षसः साम्राज्यप्रदानाद्भुतः। नेमिसूनुसेवकाङ्गः कामीकर्ता कृतागमः। गभस्तिहस्तगर्भस्थः गम्भीरगगनचारी। वासुदेव पुण्यफल वासवानुजतत्परः। वनवासी बद्धश्रद्ध विशाखजनप्राप्यवान्। गानप्रिय गानलोल गायकरत्नदायकः। गानगन्धर्वसंसेव्य गानसुमार्चनप्रीतः। महासेन सेनकरो महानर्तनसाक्षिणः। नृत्तनृत्यनाट्यवरो नर्तनाङ्गप्रदर्शनः। पद्मदेव पद्मपूर पद्ममाल्याविभूषणः। पवनानलश्रेष्ठाङ्गः पवमानसूक्तार्चितः। नित्यश्च ईश्वरः शुद्धः सर्वव्यापिनः शाश्वतः। अमृतेनाप्लुततीर्थ आदित्यवरेण्याभयः। त्र्यम्बकदेव मनोज्ञत्रैगुण्यमनोनुकूलः। क्षीरसमुद्रराजाङ्गो श्रीमन्नगरनायकः। विराजो वीरपुरुषः सहस्राक्षः सहस्रजित्। भूमेश भौमरूपश्च भूतादिपरिसेवितः। पुरोहितदेवपति त्रैगुण्यपुरुषोत्तमः। ज्वलन्तपिङ्गलजड मकुटकुण्डलधृतः। विराडो विजयद्दिव्यो जय विजयसेवितः। उतामृतत्व ईशान ऊतिबाधा प्रशमनः। आदिदेवो देवभटो देवसेनाधिनायकः। यज्ञमतन्वतः सन्तो वसन्तो हव्यवाहनः। रूपरसगन्धस्पर्शतर्कविज्ञानसम्पदः। राजवैश्यशूद्रतनो ब्राह्मणक्षत्रियमनुः। दशदिशि वदनाङ्गो दशभुजः श्रीदेशिकः। दर्शपूर्णमासः स्वाहा दार्शनिककुलदेवः। प्रणवाकार ह्रीङ्कार प्रत्यक्ष प्रणवप्रियः। प्रणवार्थप्रदानेश प्राणप्रयाणरक्षकः। गुहावास महाश्वासग्रहगणसंसेवितः। महावक्त्रनीलबाल हुङ्कारार्णवनाडिकः। भालचन्द्रार्कलोचनः शैलनिलयकेसरी। शक्तगात्राग्निपीठस्थ रक्तवसनकोमलः। मत्तकुञ्जरसञ्चारि वित्तफलप्रदायकः। सत्तमः सप्तनिलयः सच्चिदानन्दरूपिणः। रससारज्ञसन्तुष्ट रससंस्थितः सुन्दरः। तरुपल्लवपुष्पश्च फलरूपगुणान्वितः। बिन्दुनादज्ञविमलनादश्रवणफलदः। कृपासागरमध्यस्थः करुणार्णवक्रियावरः। मन्द्रमुखरिताह्लादमनुसिद्धिप्रदशीलः। मेघनिलयमेरुस्थ मेधावीमयभूषणः। सुखस्थस्थितिलक्षणचलनिश्चलनिर्गुणः। सगुणात्मगुणाकारः सङ्गनिसङ्गसाक्षिणः। वेदतत्त्वज्ञवैभवभक्तिमुक्तिप्रदायकः। मन्त्रयज्ञतन्त्रयज्ञत्रयसिद्धिस्थसारज्ञः। त्रिपुरेशपुरैश्वर्यकवचत्रयसंयुतः। तर्कवादात्मशास्त्रज्ञ अर्ककोटिसमप्रभः। कृत्तिकातारसंयुक्तकृत्तिवासकलायुतः। लवणप्रियखट्वाङ्गो श्रवणसङ्गीतलोलः। करकङ्कणरम्याङ्गतरुपल्लवचरणः। वरनेत्रसरोरुहः किरीटमणिचकितः। रत्नभूषणदेवांशो स्वप्नदर्शनकारकः। पुष्पसौरभ्यसुदेह भूषितहेमपादुकः। क्षेत्रनिलयक्षेत्रज्ञक्षेत्रपालादिपूजितः। शशाङ्कशेखरप्राणः शास्त्रसहोदरदेवः। भूमध्यगापभरणमृगलोचनभ्रमरः। कमलार्चितस्वामिन् करकाशोभक्षितीशः। गीतामृतश्रवणाङ्गवीतशोककलान्वितः। क्रयविक्रयसन्तुष्टक्रयसाक्षिणकारकः। भवबन्धकवैभव भवरोगविमोचकः। भाग्यप्रदभाग्यतार भाग्यदेवस्थानदेवः। शुक्रविशुक्रदाक्षिण्यचक्ररूपभयङ्करः। सुमुख सुस्मितदेह सुवासनार्चनप्रियः। कुलसन्तापनिर्भिन्न कुलनायकसारथि। कुलतन्त्रकुलमोह कौलमार्गप्रपूजितः। कुलनिर्मितसारङ्ग कौलसारसारमति। विहगवेगवेदाङ्गो विन्ध्याचलस्थप्रवरः। परतत्परफलद पराशरात्मपुङ्गवः। गुळपायससम्प्रीत नेत्रहृद्रोगनाशकः। कण्ठाभरणधराङ्गो चण्डालकुलदेवतः। घृतपायससुप्रीतचन्दनांशचन्द्रधारी। कुजसल्लापरक्ताङ्गो अजपालसमर्चितः। धैर्यदस्थैर्यदप्रेम हविसान्नप्रियमनः। बुधांशो बोधवरदो बोधशून्यनिवारणः। हरिताम्बरविद्यांशो क्षीरपायससम्प्रीतः। गुरुतमो वटवृक्षो गूढमन्दस्मितवरः। सुज्ञानविज्ञानप्रदो सन्तानसन्तोषप्रदः। शुक्रदेव विशुद्धात्म शुक्रदाक्षिण्यधवलः। घृतान्नमानसश्रेयगेहवैवाहिकप्रदः। शनैश्वरा प्रमोदाङ्ग शाश्वतश्रीश्रविष्ठाङ्गः। तिलमाशान्नमनाङ्ग नीलधरायुर्वर्धकः। दुर्वायुक्तमालाधरः सर्वसर्पदोषहरः। राहुबल बाहुबल रत्नसौवर्णशृङ्खलः। दर्भाकूर्चभयभ्रंश दयाकरकेतुमयः। चित्रवस्त्रविविक्ताङ्गो पुत्रद मोक्षदसूत्रः। विहाय स प्रियः साधु पूर्णचन्द्रनिभाननः। विश्वहस्तपाशहन्त्रः पशुपालप्रियं वदः। ज्ञानविज्ञानसंवेद्यः सुज्ञानपरिदेशिकः। सर्वभूतपरित्राणः सकलेशहलायुधः। अतलं यो परब्रह्मः सुतलं यो परं तपः। वितलं यो परमेशरसातलं यो चिरं नृपः। डम्भग्नो आडम्बराशो डामर्यादिभिरावृतः। अद्रिवासोन्द्रियासक्त आदित्यांशसभाकरः। शान्ताकारः शत्रुनाशः शरदेन्दुशुभेक्षणः। शाश्वतं शम्भुराराध्यो शरणागतपालकः। सन्तुष्टसिंहरूपश्च ज्येष्ठश्रेष्ठः कनिष्ठिकः। इष्टशिष्टदुष्टदूरनैष्टिकब्रह्मचारिणः। देवाङ्गो देवभरतो देवादिदेवसेवितः। देवातिदेवो दैवज्ञो महादेवसुनन्दनः। गम्भीरो गगनान्तस्थः गणेश्वरसहोदरः। विहगवाहनवरो विश्वानन्दकरो व्ययः। भूतभूतभवन्नाथ भुवनत्रयसन्नुतः। भवन्नादिभवः सर्वे भोगानन्दभवोद्भवः। हेमाङ्गो हुतभुग्भोक्ता हैमवती प्रियङ्करः। हुङ्कारकेवलाचार्यः कैवल्यपददायकः। रजताद्रिनिभः पुण्यरावणान्तकहृत्प्रियः। रसज्ञो रामविरामो रासक्रीडामनप्रियः। चन्दनद्रवलिप्ताङ्गो चन्द्रानननिभाननः। मन्दारकुन्दधवलः सुन्दोपसुन्दपूजितः। अम्बिकातनयः शम्भो अबलानुतसन्निभः। अम्भोरुहाक्षसुमुखो शुम्भत्वहरसम्भवः। दक्षध्वंसो शिक्षकरो दक्षिणामूर्तितनूजः। लाक्षावर्णो दक्षकरो द्राक्षरसप्रियः शिवः। चिन्ताशोकपरिध्वंसी चिन्तामणिसमप्रभः। सन्तापहर सत्यार्थी सन्तानसुखदायकः। केदारवनसञ्चारी किरातकुलसम्भवः। कन्दर्पदर्पदूरात्मन् कुङ्कुमाङ्कितशरीरः। देवर्षिगणसम्पूज्य देवरथस्थमन्मथः। देवस्थानसुराध्यक्ष देवदेवपुरन्दरः। वाग्मी वाग्भटचैतन्य वागीश्वरेश्वरी प्रियः। वाचस्पतिर्वाङ्मयार्य वाचामगोचरप्रभुः। चराचर जगन्नाथ चारुरूपमहाद्भुतः। चित्रं चित्रान्न सम्प्रीत विचित्र हेम विग्रहः। मत्तनागप्रियो वत्सनागभणछत्रधरः। नागरत्नधर श्याम नागारिवाहनो वरः। पञ्जानन देवसूनो पञ्चभूतसमन्वितः। पञ्चकरसेव्यमानो पञ्चामृतप्रियबुधः। मनुरूपो मन्द्ररूपो मानवादिसंरक्षकः। मृडाभो मृगधराङ्गो महावीरेन्द्रवरदः। धनुर्धरो धराध्यक्षो धनधान्यप्रदायकः। धर्माङ्गो धर्मनीतिज्ञो धर्मदेवयमाग्रजः। योगीश्वरो योगफल योगीन्द्रेश्वरसन्नुतः। यज्ञप्रियो यज्ञकर्ता यज्ञयज्ञीक्रियाप्रदः। दधिप्रियो दण्डदाता दण्डकारण्यसम्भवः। दानो ध्यानमहत्तेजो दानधर्मकरोत्तमः। कामेश कामदेवेश कामसञ्जीवनौषधिः। कौशिकमुनिसेवितकृपाकराब्जमोदकः। जिष्णुप्रियो विष्णुमाभो जात्यातीतप्रवर्तकः। जनसम्मतवपुः श्रीजरामरणनाशकः। कालाकालगानलोलकालभैरवपूजितः। कनत्किङ्गिणिधराङ्गो कान्तः कादम्बरीप्रियः। क्रौञ्चगीतप्रीतमनः कौमारहृदयप्रियः। कोसलेन्द्रप्रीतशौर्ये कोकशास्त्रपारङ्गतः। चित्रकूडाद्रिसञ्चारी चित्रगुप्तसमर्चितः। चित्राचित्रविचित्राङ्गो छात्रविज्ञानदायकः। शास्त्रज्ञो शास्त्रज्ञत्राणपुत्रपौत्रप्रदायकः। सूत्रपाणिः सूत्रधरो वेत्रपाणिनः सुगात्रः। कल्पेश कल्पनीतिस्थः कल्पान्तकालरक्षितः। कल्पवर्यो कल्पपूज्यो कल्पगुणकल्पद्रुमः। सहस्रदलपद्मस्थः सायुधधरपुङ्गवः। सप्तवह्नि प्रियानन्दः षड्जस्वरस्थमूर्तिमान्। ऋषभवाहनः सन्तो ऋषिकेश ऋषिप्रियः। ऋतुकालश्रेष्ठतमर्षभस्वरकोमलः। गगनचारिणः स्वच्छगन्धर्वकिन्नरप्रियः। गानलोलभूगर्भस्थः गान्धारस्वरसंयुतः। मन्द्रप्रियतन्द्ररूपमन्त्रिणी परिसेवितः। मन्त्रसारस्वतत्तत्त्वमध्यमप्रतिमध्यमः। पञ्चाङ्गो पञ्चभूतश्च प्रपञ्चीकरणप्रियः। पञ्चप्राणप्रदः पूर्णः पञ्चमस्वरतोषितः। धन्यश्च दानवप्रीतधीरशूरपराक्रमः। धरासुरधारा प्रियद्धैवतस्वरधीमतः। नीलाम्बरसुवेषाढ्यनीलग्रीवसमर्चितः। निरञ्जनरामसेव्यो निषादज्ञानकैशिकी। पद्मपादः पद्मनाभः पद्मेश्वरकृपालयः। पद्माङ्गो पङ्गविदूरो पङ्कनिर्मार्जनपटुः। भाषको भाषाशास्त्रज्ञो भाषाभाष्यसुपण्डितः। भैरवीपुत्रः सत्पुत्रो भैषज्याङ्गोऽभिषग्वरः। मन्त्रसारः शास्त्रसारः मन्त्रतन्त्रादिसेवितः। स्तुतिप्रीतो स्तोत्रकरो शास्त्रारानुजस्वतन्त्रः। सङ्गासङ्गविविक्ताङ्गो सङ्घपरित्यागबालः। शृङ्गी सारङ्गनहुषो भृङ्गी अङ्गीरसोर्जितः। देवस्थानपरं देवः भुवनेश्वरी सुपुत्रः। दानज्ञो ध्याननिरतो दीनजनपरित्राणः। परित्राणपरायणो परिज्ञानप्रदायकः। पाशायुधधृतकरो पशुपाशविमोचकः। अद्वेष्टो निरहङ्कार आशापाशविशेषतः। समदुःख सदानन्दो ससुखक्षमसन्तुष्टः। अर्पितात्ममनोबुद्धि आञ्जनेयोत्तमः सखः। आत्मसंतृप्तमैत्रेय आत्मीयारोग्यदायकः। ज्ञानेश्वर ज्ञानऋषि ज्ञानसप्ताहयज्ञभुक्। अज्ञानतिमिरान्तक आदिक्षान्तवर्णमयः। सङ्गीतशास्त्रनिमग्न गीतामृतरसप्रियः। श्रौतस्मार्तविहितात्मा शशिशेखरमन्मथः। यागधर्मशुश्रूषाङ्ग यमयोगवासुकीशः। धरवसुधरामूर्तिधीरप्रत्यक्षप्रमाणः। वेदाभ्याससुधर्मज्ञ वेदानुमानतक्षकः। ध्रुवात्मनियमयोगो धारणगुणपवनः। दानश्रवणगुणाङ्गो दीनसमयोगासनो। आपोपमानवसन्त अक्रूरहृत्कार्कोटकः। तापसग्रहणबुद्धिश्च तमसो अहसो वसुः। शब्दागमाग्निमूर्तिश्च शङ्खप्राणायामयोगः। सत्यधर्म ऊहगुणो सात्विकाकाशमातलिः। अर्धापत्तिप्रत्याहारो अनिलो गुलिको हरिः। क्षमक्षामहरापोहो क्षत्रियगुणसम्भवः। पद्मनागो ध्यानयोगो प्रत्युषः सूर्यदेवतः। दयाकरार्थविज्ञानो दानवानलनायकः। महापद्मानुपलब्धि महाहोतः सुधारणः। शुभाचार्यो योगाचार्यो लोभनाशार्तिनाशकः। प्रभासोऽनन्तः समाधितत्त्वज्ञानैतिह्यचन्द्रः। श्रीदेवस्थानतत्त्वज्ञानैतिह्यचन्द्र ॐ नम इति। इति श्रीमहापुराणे कृष्णनारदसंवादे पूर्णप्रकाशकलितं ललितं महितं शुभम्। विष्णुमाया दिव्यसहस्रनामस्तोत्रं सम्पूर्णम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ तत्सत्।